एकोनविंशः सर्गः तस्मिन्नेव ततःकाले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपम् प्रावेपतवरारोहा प्रवाते कदलीयथा ऊरुभ्यामुदरं छाद्य बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदते वरवर्णिनी दशग्रीवस्तु वैदेहीं रक्षितां राक्षसी गणैः ददर्श दीनां दुःखार्तां नाभं सन्नामी वार्णवे असंवृतायामासीनां धरण्यां संशितव्रताम् छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः मलमण्डन दिग्धाङ्गीं मण्डनार्हाममण्डनां मृणालीपङ्कदिग्धेव विभाति न विभाति च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैर्यान्तेमिव मनोरथैः शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं रामां राममनुव्रतां चेष्टमानामथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां गृहेणेव रोहिणीं धूमकेतूनां वृत्तशीले कुले जातां आचारवती धार्मिके पुनःसंस्कारमापन्नां जातामिव च दुष्कुले सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां प्रज्ञामिव परीक्षीणाम् आशां प्रतिहतामिव आयतीमिव विध्वस्ताम् आज्ञां प्रतिहतामिव दीप्तामिव दिशं काले पूजामपहतामिव पौर्णमासीमिव दिशां पौर्णमासीमिव निशां तमोग्रस्तेन्दुमण्डलां पद्मिनीमिव विध्वस्तां हतशूरां चमूमिव प्रभामिव तमोध्वस्ताम् उपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव उत्कृष्टपर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टामाकुलामिव पद्मिनीं पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परया मृजया हीनां कृष्णपक्षे निशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीमचिरोद्धृताम् गृहीतामालितां स्तम्भे यूथपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमाना मयत्नतः नीलया नीरदापाये वनराज्यामयीमिव
उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां कृशां धीनां अल्पाहारां तपोधनां आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम् समीक्षमानां रुदतीमनिन्दितां सुपक्ष्मतां रायत शुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुंदरकांडे एकोनविंशः सर्गः।